ॐ श्रीमात्रे नमः। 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 चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि प्रकृतिभिः चतुश्चत्वारिंशद् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणाः परिणताः। चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि प्रकृतिभिः चतुश्चत्वारिंशद् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणाः परिणताः। चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि प्रकृतिभिः चतुश्चत्वारिंशद् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणाः परिणताः। चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि प्रकृतिभिः चतुश्चत्वारिंशद् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणाः परिणताः। चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि प्रकृतिभिः चतुश्चत्वारिंशद् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणाः परिणताः। चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि प्रकृतिभिः चतुश्चत्वारिंशद् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणाः परिणताः। चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि प्रकृतिभिः चतुश्चत्वारिंशद् वसुधलकलाश्रत्रिवलय त्रिरेकाभिः सार्धम् तव चरणकोणाः परिणताः। चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि
पृथिवी चतुश्चत्वारिंशत् वसुधनकलाश्रत्रिवलय त्रिरेकाभिस्सार्धं तव चरणकोणाः परिणताः चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि पृथिवी चतुश्चत्वारिंशत् वसुधनकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोणाः परिणताः चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि पृथिवी चतुश्चत्वारिंशत् वसुधनकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोणाः परिणताः चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि पृथिवी चतुश्चत्वारिंशत् वसुधनकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोणाः परिणताः चतुर्भिश्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि पृथिवी चतुश्चत्वारिंशत् वसुधनकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोणाः परिणताः ॐ श्रीमात्रे नमः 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 ॐ श्रीमात्रे नमः